ॐ नमो भगवते वासुदेवाय। तृतीयस्कन्धः। अध विंशतितमोऽध्यायः। शौनक उवाच। महीं प्रतिष्ठामध्यस्य सौते स्वायम्भुवो मनुः कान्यन्वदिष्टद्वाराणि मार्गायावरजन्मनां चत्ता महाभागवत कृष्णस्यैकान्तिकः सुहृत् यस्तत्याजाग्रजं कृष्णे सापत्यमखवानिति द्वैपायनादनवारो महत्त्वे तस्य देहजः सर्वात्मना श्रितकृष्णं तत्परांश्चाप्यनुव्रतः किमन्वपृच्छन्मैत्रेयं विरजास्तीर्थसेवया उपगम्य कुशावर्त आसीनं तत्त्ववित्तमं तयो संवदतो सूत प्रवृत्ता ह्यमला कथाकाम् आपो गंगा इवाखग्निर्हरे पादाम्बुजाश्रयाकाम् तानः कीर्तय भद्रं ते कीर्तन्योदारकर्मणः रसज्ञः कोऽनुतृप्येत हरिलीलामृतं पिबन् एवमुग्रश्रवा पृष्ठ ऋषिभिर्नैमिषायनैः भगवत्यर्पिताध्यात्म स्थानाः श्रूययामिति। सूत उवाच। हरे धृतक्रोडतनोत्स्वमायया निशम्य गोरुद्धरणं रसातलात् लीलां हिरण्याक्षमवज्ञया हतं संजातहर्षो मुनिमाह भारतः। विदुर उवाच। प्रजापतिपति सृष्ट्वा प्रजासर्गे प्रजापतिन् किमारभत मे ब्रह्मन् प्रभ्रभ्यूह्यव्यक्तमार्गभित् ये मरीच्यादयो विप्रा यस्तु स्वायम्भुवो मनुः ते वै ब्रह्म आदेशात् कथमेतद्भावयन् सद्वितीया किमसृजन् स्वतन्त्रा उद कर्मसु आहो स्वत्संहता सर्व इदं स्वसमकल्पयन्। मैत्रेय उवाच। देवे दैवेन दुर्वितर्क्येण परेणा निमिषेण च जातक्षोभाद् भगवतो महानासीत् गुणत्रयात् रजप्रधानन्नान्महद स्त्रीलिङ्गो दैवचोदितात् जातः सस्सर्जभूतादिर्वियदादीनि पश्चशः तानि चैकैकश सृष्टुं समर्थानि भौतिकं संहत्य दैवयोगेन हैममण्डमवासृजन् शोषयिष्टाब्दिसलिले आण्डकोशो निरात्मकः साग्रं वै वर्षसहस्रम् अन्ववात्सीतमीश्वरः तस्य नाभेरभूत्पद्मं सहस्रार्कोरुदीदिति सर्वजीवनिकाययौ यात्र स्वममभूत्स्वराट् सोऽनुविष्टो भगवता यशेते सलिलाशये लोकसंस्थां यदा पूर्वं निर्ममे संस्थया स्वयां ससर्ज छायया विद्यां पञ्चपर्वाणमग्रदक तामिश्रमण्डतामिश्रं तमोमोको महातमकं विससर्जमात्मन कायं नाभिनन्दं स्तमोमयं जगृहुर्यक्षरक्षांसि रात्रिं च्युत्यत्समुद्भवाम् क्षुत्यद्भ्यामुपसृष्टांस्ते तं जग्धुमभिद्रुद्रुवुः मां रक्षतैनं जद्वध्वम् इत्युच्चक्षुत्यदृढदराः देवस्थानाः संविघ्नो मामांक्षदरक्षद अहो मे रक्ष यक्षरक्षांसि प्रजायूयं बभूविद देवता प्रभयाया दिव्यन् प्रमुगतो सृजत् ते आर्षार्षुर्देवयन्तो विसृष्टां तां प्रभामहः देवो देवाञ्जघनतः सृजदस्मादिलोलुपान् त एनं लोलुपतया मैथुनायाभिपेदिरे तदो हसन् स भगवान् असुरैर्निरपत्रपहैः अन्वीयमानस्तरसा क्रुद्धो भीतपरापतत् सप उपव्रज्य वरदं प्रपन्नार्तिहरं हरिम् अनुग्रहाय भक्तानाम् अनुरूपात्मदर्शनं पाहि मां परमात्मंस्ते प्रेषणे ज्ञासृजं प्रजाकां तायिमाय भिदुं पावा उभाक्रामन्ति मां प्रभो त्वमेक किल लोकानां क्लिष्टानां क्लेशनाशनः
त्वमेक क्लेशदस्तेषाम् अनासन्नपदां तव सोऽवधार्यास्य कार्पण्यं विविक्ताध्यात्मदर्शनक विमुञ्जात्मतनुं घोराम् इत्युक्तो विमुमोचक तां क्वणच्चरणाम्बोजां मदविह्वललोचनां काञ्चीकलापविलदां सदुकुलच्छन्नरोदसम् अन्योन्यश्लेषयो तुङ्ग निरन्तरपयोधरां सुनासां सुद्विजां स्निग्धम् हासलीलावलोकनां गुहन्तीं विरिडोयात्मानं लीलाळकवरूधिनीम् उपलभ्यासुराधर्म सर्वे समुमुहुस्त्रियम् अहो रूपमको धैर्यम् अहो अस्या नवं वयकम् मध्ये कामयमानानाम् अकामेव विसर्पति विदर्कयन्दो बहुधा तां सन्ध्यां प्रमदाकृतिम् अभिसम्भाव्य विसृम्भात् पर्यप्रच्छन् कुमेधसः कासिकास्यासिरम्भोरु को वार्धस्तेऽत्र भामिनी रूपद्रविणपण्येन दुर्भगानो विबाधसे या वा काचित्त्वमबले दिष्ट्या सन्दर्शनं तव उत्सुनो शीक्षणामाणानां किं कन्दुकक्रीडया मनः नैकत्र ते जयति शालिनी पादपद्मं क्नन्द्यामुकुकरदलेन पतत्पदङ्गं मध्यं विशिदीदति बृहत्स्तनभारभीदं शान्देव दृष्टिरमला सुशिखां समूहकाम् इति सायन्दनीं सन्ध्याम् असुरा प्रमदायतीं प्रलोभयन्तीं जगृहुर्मत्वा मूढधियस्त्रियं प्रहस्य भागगम्भीरं जिक्रन्त्यात्मानमात्मनां कान्त्या ससर्ज भगवान् गन्धर्वाप्सरसां शृगणान् विसर्जत्तनुं तां वै ज्योत्स्नां कान्तिमतीं प्रियां त एव चाददु प्रीत्या विश्वासस्सुपरोगमाकां सृष्ट्वा भूतपिशाचाश्च भगवानात्मनतन्द्रिणां दिग्वाससो मुक्तकेशान् वीक्ष्यच्चामीलयदृशौ जगृहुस्त्वस्पृदृष्टां तां जृम्भणाख्यां तनुं प्रभोः निद्रामिन्द्रियविक्लेदो यया भूतेषु दृश्यते येनोच्छिष्टां दर्शयन्ति तमुन्मादं प्रचक्षते ऊर्जस्वन्दं मन्यमान आत्मानं भगवान् जगाम साध्यान् गणान् पितृगणान् परोक्षेणासृजत् प्रभुः त आत्मसर्गं तं कायं पितर प्रतिपेदिरे साध्येभ्यश्च पितृभ्यश्च कवयो यद्विदतन्वते सिद्धान् विद्यान्तरांश्चैव तिरोधानेन सोत्सृजित् तेभ्यो दत्तात्ममात्मानम् अन्तर्धानाख्यमद्भुतं स किन्नरान् किं पुरुषान् प्रत्यात्मेनासृजत् प्रभुः मानयन्नात्मनात्मानम् आत्माभासं विलोकयन् ते तु तज्जगृहुरूपं त्यक्तं यत्परमेष्टिना मिथुनीभूय गायन्तस् तमेवोषसि कर्मभिः देहेन वैभोगवदा शयानो बहुचिन्तया सर्गेऽनुपचिते क्रोधात् उत्सुसर्जः तद्वपुः ये हि यन्दात्मुदकेशाम् अकयस्ते गजर्जिरे सर्पाभिसर्पदः क्रूरा नागाभो गुरुकन्दराकाम् स आत्मानं मन्यमानः कृतकृत्यमिवात्मभुः तदा मनून् ससर्जां दे मनसा लोकभावनान् तेभ्यः सोऽत्यसृजन् स्वीयं पुरं पुरुषमात्मवान् तान् दृष्ट्वा ये पुरा सृष्टा प्रशस्यं सुप्रजापतिम् अहो एतज्जगत्सृष्टु सुकृतं वदते कृतं प्रतिष्ठिता क्रिया यस्मिन् सागम् अन्नमदामहे तपसा विद्यया युक्तो योगेन सुसमाधिना ऋषिर्ऋषिर्ऋषिकेश ससर्जोऽभिमदा प्रजाकां तेभ्यश्चैकैकशस्वस्य देहस्यांशदमादजकां यत्तत् समाधियोगर्थित् तवो विद्याविरक्तिमद् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 20तमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।